chapter 11, sloka 21. Amihi tvam surasanga vishanti. Amihi tvam surasanga vishanti. Amihi tvam surasanga vishanti. Kechid bhita pranjalayo grinanti. Kechid bhita pranjalayo grinanti. Kechid bhita pranjalayo grinanti. अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति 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 स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः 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 स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.